भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु
ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं
आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति
मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति। मम अपि आशीर्वादं ददातु शनिदेव। भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान्
क्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात्
जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव भगवन् त्वं सर्वे शक्तिशालिनः यः त्वां शनिवासरे पूजयति तस्य जीवनात् सर्वक्लेशान् हरन्ति मम अपि आशीर्वादं ददातु शनिदेव